ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरोन्मीलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति सुपदान्तिकम्। नमः ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते कृष्णबलराम स्वामिनिति नामिनी श्रीलप्रभुपादशिष्येषु केवलं व्रतवासिनं वादवंशावतंसां हंसं ध्वान्तान्तकं नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद। वाङ्मयेषु मधुरा हरिगाथास्तासु कृष्णचरितान्यमृतानि तेष्वपि प्रमददिव्यधुनिं मे रासकेलिमनुमज्जतु चेतः। यः स्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितीर्षतान्तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यम् तं व्याससूनुमुपयामि गुरुन्मुनीनाम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ॐ नमः श्रीराधागोविन्ददेवाय। दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः। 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 दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष
निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः दुःसह प्रेष्ठविरह तीव्रतापधुता शुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः सकृद्देव प्रपन्नाय हवास्मिति च याचते अभयं सर्वभूतेभ्यो ढदाभ्येतत्प्रतं मम स्थिते मनसि सुस्वस्थे शरीरे सति यो नर धातु साम्ये स्थिते स्मर्ता विश्वरूपं च मामजं ततस्तं म्रियमाणं तु काष्ठं पाषणसन्निभम् अहं स्मरामि मद्भक्तं न यामि परमां गतिम्
ॐ यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। श्रीहरये नमः। श्री राधा गोविंद भगवान की जय।